अथ चतुर्थोऽध्यायः व्यास उवाच इति ब्रुब्राणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्धः कुलपतिः सूतं वह वृचः शौनको ब्रवीत् शौनक उवाच सूत सूत महाभाग वद नो वदतां वर कथां भागवतीं पुण्यां यदाह भगवाञ्छकः कस्मिन् युगे प्रवृत्तेयं स्थाने वाकेन हेतुना कुतः संचोदितः कृष्णः कृतवान् संहितां मुनिः तस्य पुत्रो महायोगी समद्रिं निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढ़ो मूढ़ इवेयते दृष्ट्वानुयान्तमृषिमात्मजमाप्यनग्नं देव्योरिया परिदधूर्न सुतस्य चित्रं तन्वीक्ष्य पृच्छेति मुनो जगदुस्तवास्ति स्त्रीपुंभिदा न तु सुतस्य विविक्तदृष्टेः कथमालक्षितः पौरेः संप्राप्तः कुरुजांगलान् उन्मत्तमूकजडवद् विचरन् गजसाह्वये कथं वा पाण्डवेयस्य राजर्षे मुनिना सह संवादः सम्भूतात् यत्रे सा सात्वती श्रुतिः सगोदेहनमात्रं हि गृहेषु गृहमेधिनाम् अपेक्षते महाभागस्तीर्थीकुर्वंस्तदाश्रमम् अभिमन्युसुतं सूत प्राहुर्भागवतोत्तमं तस्य जन्म महाश्चर्यं कर्माणि च गृणीहिनः स सम्राट कस्य वा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्ट गंगाया मनादृत्याधिराट्श्रियं नमन्ति यात्पादनिकेतमात्मनः शिवाय हानीय धनानि सत्रवः कथं स वीरः श्रियमङ्गदुस्तज्ञां युवै सतोत्सष्टुमहोसहासुभिः शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनः जीवन्ति नात्मार्थमसो पराश्रयं मुमोच निर्विद्य कुतः कलेवरं तत्सर्वं नः समाचक्ष्व पृष्टो यदीह किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत्र छान्दसात् सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशरात् योगी व्यासव्यं कलया हरेः स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचि बिभिक्त देश आसीन उदिते रविमण्डले परावरज्ञः स ऋषिः काले नाव्यक्तरंहसा युगधर्माव्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिरासं च तत्कृतम् अश्रद्धधाम्नां निसत्त्वान् दुर्मेधान् रसितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यद् दधो हितममोघदृक् चातुर्होत्रं कर्मशुद्धं प्रजानां वीक्ष वैदिकं व्यादधाद् यज्ञ संत्वैते वेदमेकं चतुर्विधं ऋग्यजुर्सामार्थव्याख्या वेदश्चत्वार उद्धृतः इतिहास पुराणं च पञ्चमो वेद उच्यते तत्र वेगधरः पैलः सामगो जैमिनिः कविः वैशंपायन एवैको निष्णातो यजुसामुतः अर्थवांगी रसामासित सुमन्तार्दारुणो मुनिः इतिहास पुराणानां पिता मे रोमहर्षणः त एत ऋषयो वेदं स्वं स्वं व्यासान्यनेकधा शिष्ये प्रशिष्येस्तच्छिस् सर्वे दास्ते साखिनो भवान् त एव वेदा दुर्मेधार धार्यन्ते पुरुषैर्यथा एवं चकार भगवान् व्यासः कृपणवत्सलः स्त्रीशूद्र द्विजबन्धूनां त्रयी न श्रुतिगोचरा कर्म श्रेयसि मूढानां श्रेयः एवं भवेदिह इति भारतमाख्यानां कृपया मुनिना कृतम् एवं प्रवृत्त्यस्य सदा भूतानां श्रेयसि द्विजः सर्वात्मा केनापि यदा
नातुस्यद्रिधयंततः नाति प्रसीदध्रिद्दयः सरस्वत्यास्तते सुचौ वितर्कयान् बिभिक्तस्थ इदं प्रोवाच धर्मवृत् धृतव्रतेन हि मया छन्दांसि गुरवोग्नयः मानिता निर्वलीकेन गृहीतं चानुशासनं भारतव्यपदेशेन आम्नायार्थाश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि वत मे द्वेहा ध्यात्मा चैवात्मना विभुः असम्पन्ना इवाभाति ब्रह्मवर्चस्य सत्तमः किम्बा भागवता धर्म न प्रायेण निरूपितः प्रियः परमहंसानां त एव युच्युतः प्रियः तस्यैवं खिलमात्मानं मन्ये मानस्य खिद्यतः कृष्णस्य नारदो भाग्या दाश्रमं प्रागुदारितं तमभिज्ञाय सहसा प्रत्युत्थायागतं मुनिः पूजयामास विधिवत् नारदं सूरपूजितम् इति श्रीमद्भागवते श्रीमहापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषयोप्याख्याने चतुर्थोऽध्यायः।